पौत्रमकल्मषम् पराशरात्मजं वन्दे सुखदातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणार्थेन जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे ज्ञानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाकृतासनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरलभ्रैर्विरचितैः मुक्तपीयूषवर्षैः आनन्दीना पुण्यैर्मुकुन्दः भूपादो यस्य नाभिर्वियदसुरानिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्यौ मुखमपि नहनो यस्य वासेयमग्निः अन्तस्तं यस्य विश्वं सुरनरकगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं भृगुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोभासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य एव सिंहासनोपरि आसीनामम्बुदश्यामं आयताक्षमलकृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये विश्वं विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च भूतानां परमागतिः अव्ययः पुरुषः साक्षी शैवज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुर्भूतादिनिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुष्यश्च सविष्टस्ततिरो ध्रुवः अग्राय शाश्वतो कृष्णो लोहिताक्ष प्रवर्तनः प्रभुतः श्रीगुरुधाम पवित्रं मङ्गलं परम् ईशानप्राणदः प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमीदन्ति मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञाकृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजापवः अहः संवत्सरो व्यालः प्रज्ञासर्वदर्शनः सर्वेश्वरः सिद्धः सिद्धिः सर्वलक्षणः कृशः कविरमेयात्मा सर्वयोगविनिष्ठः स्वस्वसुमना सत्यः समासः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषभः
वैशेनो जनार्दनः वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षस्याध्यक्षो धर्माध्यक्षस्कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः वाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनवो विजयो जेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः सुचिरुचितः अतीन्द्रः सर्गः सर्गो
विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मित्रविक्रमः कालनेमी महावीरशोभेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशवः हरिः कामदेव कामकाल कामी कान्तर्जागमः अनिर्देशः पुष्टिष्णो हीरो दन्तोजनजयः ब्रह्मण्यो ब्रह्मविद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेज महारगः महाप्रभुर्महायज्ञ महायज्ञो महामतिः सव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूर्णयः पुण्यपुण्यकीर्तिगणामयः मनोजवस्तिर्धरो वसुदेवः वसुप्रदः वसुप्रदो वासुदेवो वसुप्रसन्ननामलिः सद्गतिः सद्गतिः सत्तः सद्बुद्धिः सत्परायणः सूर्यसेनो यदुश्रेष्ठः सन्निवासः सुयामनः भूतावासो वासुदेवः सर्वसुनिलयो नलः गर्भहारकलो कृतो विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिर्शताननः एकोनैकस्तः किं यत्रं पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वरमश्चन्दनाङ्गदी वीरः शून्यो दुराशरः अमानिमानदो मान्यो लोकस्वामी लोकदृत् सुमेधा
श्रीशपावनाशनः चक्रीशान्तरद्वागदाधरः सर्वप्राणनायकः सर्वप्राणनायक ॐ नमः इति वनमाली गगीशादी शक्ति चक्री जनन्यति श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु ॐ नमः इति Good job, all of you. This is really, even for adults, I'm sure some of you would agree with me. It's a very difficult feat for even for adults to do it. But it's so nice that they have learned, they are able to recite the whole Vishnu Sahasranama. The good thing, remember this, if you recite Vishnu Sahasranama fully, it works like therapy on you. It takes care of your health, your physical and mental health. Make it a habit to do it daily or weekly, whatever. Since you know it, you have it with you for life. Thank you again. So now, because you just learned it, it may take half an hour or some of you 40 minutes. But if you keep doing it every day, it hardly take less than 10 minutes. Believe me. Okay? Can you all promise me that you will start reciting every single day from now on? Sure? Promise? Pinky promise? Thank you. So very soon, all of these kids will be learning Lalita Sahasranama in a week or 2 weeks. And the next question, when our kids, these young kids will be learning Vishnu Sahasranama. That will be September because some of you joined recently. The reason for that is better pronunciation. For example, Achyutashtakam. Achyutashtakam covers almost all the names. The same names will repeat in Vishnu Sahasranama. So that is the reason why I selected these particular shlokas. There are a lot of shlokas on Krishna, but why Achyutashtakam? Because the same names will repeat in Vishnu Sahasranama. So there is a lot of thought, and Vishnu Sahasranama book, the front page, lot of questions, even for myself too. How to recognize the grammar. What is the dot in English? What is the dot above the word? What is the dot below the word? What is the line? What is Dandi? What is Purna Dandi? All that. So everything is clearly mentioned. It's not English is, you will miss out something. No, there is a clear pronunciation how to recite every word clearly with the proper grammar. So please read the entire grammar and help your kids, and I am always there. See you all again Monday. So Monday there is class, okay? Yeah. If you could all form a line to collect the books, and then there is another line to collect the food, snacks are there, okay? So one quick second, I really want to thank for Mohit and Kaushal for doing great job. Can you all give a round of applause for these two amazing kids? It really needs a lot of courage to do an MC job. I know how hard it is. I felt the same way how you both would have felt today. Okay? Talking is not that easy, but you did amazing job. Thank you so much again. Please collect your books and then followed by simple snack. Thank you again for joining us today. Make sure you collect your book. Anu is going to come take that and also the snack.
चल रहा है करेक्ट ओके నేను That's a good thing. It's okay, stop this, right? I was going Stop to. this? Stop. This one? Come. Stop. Whoever wants to pause, I'm going to pause it.